विपञ्चनयनं देवं जटामुकुटमण्डितम् चन्द्रकोटिप्रतिकाशम् चन्द्रार्धकृतशेखरम् पञ्चवक्त्रं विशालाक्षं सर्पगोनासमण्डितं वृश्चिकैरग्निवर्णाभैरतु विराजितम् पञ्चवक्त्रविशालाक्षं सर्पगोनासमण्डितं वृश्चिकैरग्निवर्णाभैरतु विराजितम् पालमालाभरणं मुण्डखेटकधारिणम् पाशाङ्कुशधरं देवम् शरहस्तं पिनाकिनम् वरदाभयहस्तं च खड्गखट्वाङ्गधारिणं वीणाडमरुहस्तं च घण्टाहस्तशूलिनं वरदाभयहस्तं च खड्गखट्वाङ्गधारिणं वीणाडमरुहस्तं च घण्टाहस्तशूलिनम् वज्रदण्डकृताटोपं परश्वायुधहस्तकम् उद्गरेण विचित्रेण वर्तुलेन विराजितं सिंहचर्मपरिधानं गजचर्मोत्तरीयकम् अष्टादशभुजं देवं नीलकण्ठं सुजेतसम् ऊर्ध्ववक्त्रं महेशानि स्फटिकाभं विचिन्तये आपितं पूर्ववक्त्रं तु नीलोत्पलदलप्रभगृह् दक्षिणं तु विचिन्त्याहं वामं चैव विचिन्तये दाडिमी कुसुमप्रख्यं कुङ्कुमोदकसन्निभं चित्तबुद्धप्रतिकाशं पश्चिमं चितचिन्त वत्सन्तभैरवं देवं सर्वकामफलपदं यादृशं भैरवरूपं भैरव्यास्तावेव हि श्रीमद्भैरवनाथस्य तस्मो सङ्गे विराजिताम् भैरवं चैवमघोरां शक्तिमुत्तमां ध्यायन् भक्त्या तु युक्तात्मा क्षिप्रं सिद्धेति